ఓం శ్రీ గురుభ్యో నమః. హరి ఓం. ఓం నమః సదసే నమః సదసస్పతయే నమః సఖీనాం పురోగాణాం చక్షుషే నమో దివే నమః పృథివ్యై సప్రదసభాం మే గోపాయ ఏ చ సభ్యా సభాసతః తానింద్రియావతః కురు సర్వమాజురుపాసతాం సర్వేభ్యో భక్తమహాజనేభ్యో నమో నమః. ఓం ధ్రువంతే రాజా వరుణో ధ్రువం దేవో బృహస్పతి ధ్రువంత ఇంద్రశ్చాగ్నిశ్చ రాష్ట్రం ధారయతాన్ ధ్రువం అయం సుముహూర్తో అస్తో సుప్రతిష్ఠితమస్తో. గురుర్బ్రహ్మా గురుర్విష్ణుర్గురుర్దేవో మహేశ్వరః గురుః సాక్షాత్ పరం బ్రహ్మ తస్మై శ్రీ గురవే నమః. ఆచార్యః ప్రాణానాయమ్య ఓం భూః ఓం భువః ఓం శవః ఓం మహః ఓం జనః ఓం తపః ఓం సత్యం ఓం తత్సవితుర్వరేణ్యం భర్గో దేవస్య ధీమహి ఓం ఓం ఆపో జ్యోతిరసమృతం బ్రహ్మ భూర్భువస్సు వరోం శుక్లాంబరధరం విష్ణుం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్ సర్వవిఘ్నోపశాంతయే. యస్యద్విరదవక్త్రాద్యాః పారిషద్యాః పరశ్యతం విఘ్నం నిఘ్నంతి సతతం విశ్వక్సేనం తమాశ్రయే. తదేవ లగ్నం సుదినం తదేవ తారాబలం చంద్రబలం తదేవ విద్యాబలం దైవబలం తదేవ లక్ష్మీపతే అంగ్రియుగలం స్మరామి. యత్ర యోగేశ్వర కృష్ణో యత్ర పార్థో ధనుర్ధరః తత్ర శ్రీవిజయో భూతి ధ్రువా నీతిర్మతిర్మమ. స్మృతే సకల కళ్యాణ భాజనం యత్ర జాయతే పురుషం తమజం నిత్యం వ్రజామి శరణం హరిం. సర్వదా సర్వకార్యేషు నాస్తి తేషామమంగళం. తేషాం హృదిస్థో భగవాన్ మంగళాయతనో హరిః. లాభస్తేషాం జయస్తేషాం కుతస్తేషాం పరాభవః. ఏషా విండీవరశ్యామో హృదయస్థో జనార్దనః. ఆపదామపహర్తారం ధాతారం సర్వసంపదాం. లోకాభిరామం శ్రీరామం భూయో భూయో నమామ్యహం. శ్రీలక్ష్మీనారాయణాభ్యాం నమః. సీతారామాభ్యాం నమః. సపరివార సమేతాయ వాణీ హిరణ్యగర్భాభ్యాం నమః. ఉమామహేశ్వరాభ్యాం నమః. క్షేత్రాదిదేవతాభ్యాం నమః. ప్రార్థనాన్ సమర్పయామి. కరిష్యమానస్య శ్రీ సత్యనారాయణ స్వామి వ్రత నిర్విఘ్నేన సిద్ధ్యర్థం సమస్త ఆదో నిర్విఘ్నేన సిద్ధ్యర్థం ప్రారిప్సితస్య కర్మణః నిర్విఘ్నతా సిద్ధ్యర్థం ఆదో శ్రీ విశ్వక్సేన మహాగణపతి పూజాం చ కరిష్యే. తరంగం కలశ పూజాం కరిష్యే. కలశాని గంధపుష్పాక్షతైరభ్యర్చ్య కలశస్య ముఖే విష్ణుః కంఠే రుద్రాసనాశ్రితాః. మూలే తత్ర స్థితః మధ్యే మాతృగణాః స్మృతాః. కుక్షౌ తు సాగరాः సర్వే సప్తద్వీపా వసుంధరాः. ఋగ్వేదోऽథ వై సర్వేదः సామవేదో అథర్వణः. అంగైశ్చ సహితాः సర్వే కలశాంబుసమాశ్రితాः. ఆయాం తదేవ పూజార్థం దురిదక్షయకారికాः. గంగే జయమునే చైవ గోదావరి సరస్వతి నర్మదా సింధు కావేరీ జలేస్మిన్ సన్నిధిం కురు. తజ్జలేన పూజాద్రవ్యాని ప్రోక్ష పూజాస్థలాని ప్రోక్ష ఆత్మానం చ ప్రోక్ష. శ్రీ విశ్వక్సేన మహాగణపతి ప్రార్థనం కరిష్యే. ఓం విశ్వక్సేనం చతుర్బాహుం శంఖచక్రగదాధరం ఆసీనం తర్జనీ అస్తం విశ్వక్సేనం నమామ్యహం. గౌరీపుత్రగణాధ్యక్ష సర్వవిఘ్న నివారక. అస్మిన్ కర్మణి సర్వస్మిన్ నిర్విఘ్నం కురు సిద్ధయే. వక్రతుండ మహాకాయ సూర్యకోటి సమప్రభా నిర్విఘ్నం కురు మే దేవ సర్వకార్యేషు సర్వదా. ఓం గణానాం త్వా గణపతిగం నమామహే కవిం కవీనాం ఉపమశ్రవస్తమం. జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పత ఆనః శృణ్వన్నోతిభిస్సేద సాదనం. ఓం శ్రీ విశ్వక్సేన మహాగణాధిపతయే నమః. ఓం భూః విశ్వక్సేన మహాగణపతిమావాహయామి. భువః విశ్వక్సేన మహాగణపతిమావాహయామి. ఓం శవః విశ్వక్సేన మహాగణపతిమావాహయామి. విశ్వక్సేన మహాగణాధిపతయే నమః. ధ్యాయామి ధ్యానం సమర్పయామి. ఆవాహయామి రత్నసింహాసనం సమర్పయామి. సపరివార సమేతాయ విశ్వక్సేన మహాగణాధిపతయే నమః. హస్తయోః అర్ఘ్యం సమర్పయామి. పాదారవిందయోః పాద్యం సమర్పయామి.
ओम मुखे आचमनीयं समर्पयामि स्नपयामि स्नानांगं शुद्ध आचमनीयं समर्पयामि वस्त्र उपवीतार्थम् अक्षतान् समर्पयामि दिव्य श्री चंदनं धारयामि विश्वक्सेन महागणाधिपतये नमः ऊर्ध्वपुण्डतिलकां धारयामि अलंकरणार्थे हरिद्रा कुंकुमचूर्णं धारयामि आभरणार्थे अक्षतानि समर्पयामि पुष्पैः पूजयामि श्रीमते नमः सूत्रवदिनाथाय नमः वेत्रपाणये नमः प्रभाकरसमप्रभाय नमः विश्वरक्षपराजनाय नमः ओम विनायकाय नमः विघ्नराजाय नमः गौरीपुत्राय नमः स्कंदाग्रजाय नमः अव्ययाय नमः सपरिवार समेताय विश्वक्सेन महागणाधिपतये नमः नानाविध परिमलपत्र पुष्पाणि समर्पयामि ओम धूर्वसिदूर्वधूर्वन्तं धूर्वतं योऽस्मान् धूर्वदितं धूर्वयं वयं धूर्वामस्त्वं देवानामासीदुपम् आग्रापयामि उद्दीप्य स्वजातवेदो भग्नं निरृतिं मम दशोगश्चमह्यमावः जीवनं च दिशो दिशा प्रत्यक्ष धूपदीपानन्तरम् आचमनीयं समर्पयामि सेव्यफलं नारीकेलकण्डद्वय कदलीफलम् एतत् सर्वमहानैवेद्यं निवेदयामि निवेदनानन्तरं पुनराचमनीयं समर्पयामि विश्वक्सेनं चतुर्बाहुं शङ्खचक्रगदाधरम् आसीनं तज्जनी अस्तं विश्वक्सेनं नमाम्यहं सपरिवार समेताय विश्वक्सेन महागणाधिपतये नमः समस्तोपचारान् समर्पयामि अनया ध्यानमावाहनादि षोडशोपचार पूजया सुप्रीतः सुप्रसन्नो वरदो भवतु इदं प्रार्थ्य आचार्यः पुनः प्राणानायम्य ओम भूः ओम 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 आपो ज्योतिरसो अमृतं ब्रह्म भूर्भुवः सुवरों हरि ओम तते श्री गोविंद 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 आद्य श्री भगवतः महापुरुषस्य श्री विष्णोः आग्नेय प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीय परार्धे श्री श्वेतवराह कल्पे वैवस्वतमन्वन्तरे अष्टाविंशतितमे कलियुगे प्रथमे पादे क्रौञ्चद्वीपे रमणिकवर्षे हैन्द्रकण्ठे मेरोः उत्तरे पार्श्वे अस्मिन् वर्तमानेन व्यावहारिके प्रभवादिशित्याः संवत्सराणां मध्ये शोभकृन्नाम संवत्सरस्य उत्तरायणे शिशिरऋतो माघमासे शुक्लपक्षे पौर्णमी शुभतिथौ वासरः वासरस्तु भार्गववासरयुक्तायां मखानक्षत्र संयुक्तायां शुभनक्षत्र शुभयोग शुभकर्ण एवं गुणविशेषेण विशिष्टायाम् अस्यां शुभतिथौ श्री भगवदाग्नेय भगवत्कैङ्कर्यरूपं भगवद्भागवताचार्याणां दिव्यसन्निधौ विराजमानस्य अस्य देवदेवोत्तम देवता सार्वभौमस्य श्रीमदखिलाण्डकोटि ब्रह्माण्डनायकस्य परात्परपरवासुदेवस्य आश्रितजनपरिपालकस्य अपार कारुण्य सौशील्य वात्सल्य ऐश्वर्य सौन्दर्य महोददेः जगत्कुटुम्बिनः जगद्रक्षणार्थम् अवतीर्णस्य श्री रमादेव्या समेत श्री सत्यनारायण स्वामी देवता प्रीत्यर्थम् अद्य दिने माघमास प्रतिमासे आचरित रीत्या माघमास शुद्ध पौर्णमी अंगभूतम् अनुष्ठीयमानः सत्यनारायण स्वामी व्रत पूजाराधन कर्मणि आगतानाम् अनागतानां सर्वेषां भक्तमहाजनानां सकल क्षेम स्थैर्य धैर्य विजय वीर्य अभय आयुरारोग्य ऐश्वर्याणाम् अभिवृद्ध्यर्थं धर्मार्थ काम मोक्षाख्य चतुर्विध बल पुरुषार्थ सिद्ध्यर्थं आध्यात्मिक आदिदैविक आदिभौतिक नव नव जनित तापत्रयादि समस्त दोष निवारण सिद्ध्यर्थं दिव महोत्पाद दुस्वप्न दुष्यग्न दौर्मनस्य दुश्चिंतन आगामि सूचित वर्तमान वर्तिष्यमान सकल दुष्टारिष्ट दोष परिहार सिद्ध्यर्थं रमादेव्या समेत श्री सत्यनारायण स्वामी देवता परिपूर्ण अनुग्रह प्रसादेन सर्व अभीष्ट कामन सिद्ध्यर्थं महालक्ष्मी कृपा कटाक्ष प्रसाद सिद्ध्यर्थं अप्राप्त लक्ष्मी प्राप्त्यर्थं प्राप्त लक्ष्मी चिरकाल संरक्षणार्थं अष्टलक्ष्मी समेत
महालक्ष्मी अनुग्रह प्रसाद सिद्ध्यर्थम तत्प्रसाद सिद्धि द्वारा धन कनक वस्तु वाहनादि अभिवृद्ध्यर्थम उद्योगेषु उपरि उपरि उन्नत प्राप्ति सिद्ध्यर्थम समस्त सन्मंगल शुभ फल प्राप्त्यर्थम सर्वेषां समस्त सन्मंगल शुभ फल प्राप्त्यर्थम प्रति मासे आचरित रीत्या माघ मास शुद्ध पौर्णमी अंगभूतम श्री सत्यनारायण स्वामी व्रत पूजाराधनाख्यम आचार्य मुखेन करिष्ये कारयिष्ये अप उपस्पृश्य रिपीट वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा गौरीपुत्र गणाध्यक्ष सर्वविघ्न निवारक अस्मिन् कर्मणि सर्वस्मिन् निर्विघ्नं कुरु सर्वदा महागणपतये नमः प्रार्थनां समर्पयामि। विश्वक्सेन महागणाधिपतये नमः समस्तोपचारा पूजान् समर्पयामि यथास्थानं प्रतिष्ठापयामि शोभनार्थे क्षेमाय पुनरागमनाय च विश्वक्सेन महागणाधिपति प्रसाद सिद्धिरस्तु। ओम पूर्व संकल्पित रीत्या सर्वेषां भक्त महाजनानां सकलविध समस्त सन्मंगल शुभ फल प्राप्ति पूर्वक सर्वेषां जातकारीत्य गोचाररीत्य दशारीत्य स्थिताः जन्म नक्षत्रे जन्म राशि वशात् नाम नक्षत्रे नाम राशि वशात् जन्म अनुजन्म त्रिजन्म नक्षत्र संधि वशात् अंतर्दश अंतरांतर्दश सूक्ष्मदश प्राणदश नक्षत्र स्थिता मार्गे प्राप्त महर्दशायां प्राप्त भुक्तो भुक्तादीनां नवानां ग्रहाणां ये ग्रहाः अरिष्टस्थानेषु स्थिताः तेषां ग्रहाणाम् अत्यंत अतिशय शुभफल प्राप्त्यर्थं ये ग्रहाः शुभतरेषु स्थिताः तेषां ग्रहाणाम् अत्यंत अतिशय शुभ एकादश स्थान फल अवाप्त्यर्थं दुस्थाने स्थितग्रह स्वस्थान शुभ फलावाप्त्यर्थं स्वस्थाने स्थितग्रह सुस्थान फलावाप्त्यर्थं सुस्थाने स्थितग्रह शुभ एकादश स्थान फलावाप्त्यर्थं आदित्यादि नवग्रह क्रूरफल निवृत्ति द्वारा सौम्य फल अवाप्त्यर्थं समस्त अपमृत्यु दोष निवारण पूर्वक वेदोक्त दीर्घायुष्य प्राप्त्यर्थं सर्वेषां समस्त आदित्यादि नवग्रह शुभ अनुग्रह प्रसाद सिद्ध्यर्थं श्री सत्यनारायण स्वामी व्रताराधन मध्ये प्रथमतः आदित्यादि नवग्रह देवता पूजाराधनाख्यम अद्य करिष्ये अप उपस्पृश्य प्रथमतः सूर्यग्रहाय नमः। ओम भास्कराय विद्महे महादितिखराय धीमहि तन्नो आदित्य प्रचोदयात्। जपाकुसुम संकाशं काश्यपेयं महादितिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। अधिदेवत प्रत्यधिदेवता सहिताय रक्तवर्णं रक्तगन्धं रक्तपुष्पं रक्तगन्धमाल्याम्बरधरं रक्ताश्व रक्तचित्रधपताकादिशोभितं दिव्यमेर प्रदक्षिणीकुर्वाणां ग्रहमण्डले प्रविष्टं सांगं सायुधं सवाहनं सशक्ति सपत्नी सपुत्र सपौत्र सपरिवार समेताय सर्वालंकार भूषिताय अधिदेवत प्रत्यधिदेवता सहिताय आदित्यादि नवग्रह मंडल मध्ये प्रतिम अथ वर्तुलाकार मंडले अस्य प्रतिमायां सूर्यग्रहाय नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि रक्तसिंहासनं समर्पयामि सूर्यग्रहाय नमः इदमासनम् इदमर्चनम्। ओम चंद्रग्रहाय नमः। ओम जप दधिशंकतुषाराभं क्षीरोधार्णवसंभवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणम्। ओम आत्रेयसाय विद्महे रोहिणीशाय धीमहि तन्नच्चन्द्र प्रचोदयात्। चंद्रग्रहाय नमः। श्वेतवर्णं श्वेतगन्धं श्वेतपुष्पं श्वेतगन्धमाल्याम्बरधरं श्वेताश्वश्वेतचत्रधपताकादिशोभितं दिव्यमेर प्रदक्षिणीकुर्वाणां ग्रहमण्डले प्रविष्टं सांगं सायुधं सवाहनं सशक्ति सपत्नी सपुत्र सपौत्र सपरिवार समेताय सर्वालंकार भूषिताय अधिदेवता प्रत्यधिदेवता सहिताय सूर्यग्रहस्य आग्नेयभागे ओम अधः पश्चिमाभिमुखं चंद्रग्रहाय नमः। अस्य प्रतिमायां चंद्रग्रहमावाहयामि ध्यायामि ध्यानं समर्पयामि आवाहयामि रक्तसिंहासनं समर्पयामि
चंद्रग्रहाय नमः इदमासनमिदमर्चनम् ओम धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं धर्मराजाय विद्महे लोहितांगाय धीमहि तन्नो अंगारकः प्रचोदयात् ओम रक्तवर्णं रक्तगन्धं रक्तपुष्पं रक्तगन्धमाल्यां वरदरं रक्ताश्वरक्तचित्रधपदाकादिशोभितं दिव्यमेरुप्रदक्षिणीकुर्वाणां ग्रहमण्डले प्रविष्टं सांगं सायनं सवाहनं सशक्ति सपत्नी सपुत्र सपौत्र सपरिवार समेताय सर्वालंकार भूषिताय अधिदेवता प्रत्यधिदेवता सहिताय सूर्यग्रस्त दक्षिण पार्श्वे दक्षिणाभिमुखम अधिदेवता प्रत्यधिदेवता सहिताय अस्यायां प्रतिमायां ओम अंगारकग्रहमावाहयामि ध्यायामि ध्यानं समर्पयामि आवाहयामि रत्नसिंहासनं समर्पयामि स्थापयामि पूजयामि ओम अतः रोहिणेयाय विद्महे पीतवर्णाय धीमहि तन्नो बुधः प्रचोदयात् प्रियङ्कुकलिकाशामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम् अधिदेवता प्रत्यधिदेवता सहिताय बुधग्रहाय नमः पीतवर्णं पीतगन्धं पीतपुष्पं पीतगन्धमाल्यां वरदरं पीताश्वेतचत्रधपताकादिशोभितं दिव्यमेरुप्रदक्षिणीकुर्वाणां ग्रहमण्डले प्रविष्टं सांगं सायनं सवाहनं सशक्ति सपत्नी सपुत्र सपौत्र सपरिवार समेताय सर्वालंकार भूषिताय अधिदेवता प्रत्यधिदेवता सहिताय सूर्यग्रहस्य ईशान्य भागे उत्तराभिमुखम् अस्यां प्रतिमायाम् अधिदेवता प्रत्यधिदेवता सहित बुधग्रहमावाहयामि ध्यायामि ध्यानं समर्पयामि आवाहयामि रत्नसिंहासनं समर्पयामि स्थापयामि पूजयामि ओम बृहस्पतये नमः आंगीरसाय विद्महे सुराचार्याय धीमहि तन्नो बृहस्पति प्रचोदयात् देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिम् अधिदेवता प्रत्यधिदेवता सहिताय कनकवर्णं कनकगन्धं कनकपुष्पं कनकगन्धमाल्याम्बरधरं कनकाश्वकनकचत्ररथपताकादिशोभितं दिव्यमेरुप्रदक्षिणीकुर्वाणां ग्रहमण्डले प्रविष्टं सांगं सायनं सवाहनं सशक्ति सपत्नी सपुत्र सपौत्र सपरिवार समेताय सर्वालंकार भूषिताय अधिदेवता प्रत्यधिदेवता सहिताय ओम बृहस्पति ग्रहाय नमः सूर्यग्रहस्य उत्तर पार्श्वे उत्तराभिमुखं भूर्भुवस्वः ओम अस्यायां प्रतिमायां बृहस्पति ग्रहमावाहयामि ध्यायामि ध्यानं समर्पयामि आवाहयामि रत्नसिंहासनं समर्पयामि स्थापयामि पूजयामि ओम भार्गवाय विद्महे दिव्यदर्शनाय धीमहि तन्नः शुक्र प्रचोदयात् हिमकुंद मृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्र प्रवक्तारं भार्गवं प्रणमाम्यहम् अधिदेवता प्रत्यधिदेवता सहिताय शुक्रग्रहाय नमः श्वेतवर्णं श्वेतगन्धं श्वेतपुष्पं श्वेतगन्धमाल्याम्बरधरं श्वेताश्वश्वेतचत्रधपताकादिशोभितं दिव्यमेरुप्रदक्षिणीकुर्वाणां ग्रहमण्डले प्रविष्टं सांगं सायनं सवाहनं सशक्ति सपत्नी सपुत्र सपौत्र सपरिवार समेताय सर्वालंकार भूषिताय अधिदेवता प्रत्यधिदेवता सहिताय सूर्यग्रहस्य प्राग्भागे पूर्वाभिमुखम् अधिदेवता प्रत्यधिदेवता सहिताय शुक्रग्रहमावाहयामि ध्यायामि ध्यानं समर्पयामि आवाहयामि रत्नसिंहासनं समर्पयामि स्थापयामि पूजयामि ओम अथ शनैश्चराय नमः छायात्मजाय विद्महे नीलवर्णाय धीमहि तन्नः सौरि प्रचोदयात् अधिदेव नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्ताण्डसम्भूतं तं नमामि शनैश्चरं शनैश्चराय नमः नीलवर्णं नीलगन्धं नीलपुष्पं नीलगन्धमाल्याम्बरधरं नीलाश्वनीलचत्रधपदाकादिशोभितं दिव्यमेरुप्रदक्षिणीकुर्वाणां ग्रहमण्डले प्रविष्टं सांगं सायनं सवाहनं सशक्ति सपत्नी सपुत्र सपौत्र सपरिवार समेताय सर्वालंकार भूषिताय अधिदेवता प्रत्यधिदेवता सहिताय शनैश्चरग्रहाय नमः सूर्यग्रहस्य पश्चिम पार्श्वे पश्चिमाभिमुखं भूर्भुवस्वः शनैश्चरग्रहमावाहयामि ध्यायामि ध्यानं समर्पयामि आवाहयामि रत्नसिंहासनं समर्पयामि स्थापयामि पूजयामि ओम राहवे नमः ओम संज्ञकेयाय विद्महे महावक्त्राय धीमहि तन्नो रावः प्रचोदयात् अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं रावं प्रणमाम्यहम् अधिदेवता प्रत्यधिदेवता सहिताय रावग्रहाय नमः
धूम्रवर्णं धूम्रगन्धं धूम्रपुष्पं धूम्रगन्ध माल्याम्बरधरं धूम्राशु धूम्रचक्ररथपताकादिशोभितं दिव्यमेरो अप्रदक्षिणीकुर्वाणां ग्रहमण्डले प्रविष्टं सांगं सायिनं सवाहनं सशक्ति सपत्नी सपुत्र सपौत्र सपरिवार समेताय सर्वालंकार भूषिताय अधिदेवत प्रत्यधिदेवता सहिताय सूर्यग्रहस्य निवृत्ति भागे दक्षिणाभिमुखम् अधिदेवत प्रत्यधिदेवता सहिताय रावग्रहाय नमः आवाहयामि ध्यायामि ध्यानं समर्पयामि स्थापयामि पूजयामि ओम अतः केतवे नमः ओम चित्रांगाय विद्महे धूम्रवर्णाय धीमहि तन्नः केतुः प्रचोदयात् पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् केतुग्रहाय नमः चित्तवर्णं चित्तगन्धं चित्रपुष्पं चित्रगन्धमाल्याम्बरधरं चित्राश्वचित्ररथपताकादिशोभितं दिव्यमेरु अप्रदक्षिणीकुर्वाणां ग्रहमण्डले प्रविष्टं सांगं सायिनं सवाहनं सशक्ति सपत्नी सपुत्र सपौत्र सपरिवार समेताय सर्वालंकार भूषिताय अधिदेवता प्रत्यधिदेवता सहिताय सूर्यग्रहस्य वायुव्य भागे ओम दक्षिणाभिमुखम् अधिदेवता प्रत्यधिदेवता सहिताय केतुग्रहाय नमः आवाहयामि स्थापयामि पूजयामि आदित्यादि नवग्रह मंडल मध्ये कर्मसाद्गुण्य देवताभ्या नमः ओम दुर्गायै नमः आवाहयामि ओम गं गणपतये नमः आवाहयामि वास्तुपुरुषाय नमः आवाहयामि क्षेत्रपालकाय नमः आवाहयामि ओम अभयंकराय नमः आवाहयामि ओम मद क्षेत्रपालका समेत अभयंकर समेत सपरिवार देवताभ्या नमः आवाहयामि श्रीयै नमः आवाहयामि लक्ष्मीनारायणाभ्या नमः आवाहयामि उमामहेश्वराभ्या नमः आवाहयामि वाणी हिरण्यगर्भाभ्या नमः आवाहयामि इंद्राय नमः आवाहयामि अग्ने तेजोधिपतये नमः यमाय धर्माधिपतये नमः निवृत्ते रक्षणोधिपतये नमः वरुणाय जलाधिपतये नमः वायुवे प्राणाधिपतये नमः कुबेराय धनाधिपतये नमः ईशानाय पशुपतये नमः आवाहयामि स्थापयामि पूजयामि आवाहिताभ्यां सर्वाभ्यां देवताभ्यां नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि ऋक्तसिंहासनं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि पादारविन्दयोः पाद्यं पाद्यं समर्पयामि मुखे आचमनीयं समर्पयामि स्थपयामि स्नानाङ्गं शुद्ध आचमनीयं समर्पयामि ओम शुद्धोदकस्नानान्तरम् आचमनं समर्पयामि वस्त्रोपवीतार्थम् अक्षदान् समर्पयामि दिव्यश्रीचन्दनं धारयामि ऊर्ध्वपिण्डतिलकां धारयामि पुष्पैः पूजयामि नमः सूर्याय नमः चन्द्राय नमः अंगारकाय नमः बुधाय नमः गुरुवे नमः शुक्राय नमः शनिश्चराय नमः राहवे नमः केतवे नमः दुर्गायै नमः गणपतये नमः वास्तुपुरुषाय नमः अभयंकराय नमः क्षेत्रपालकाय नमः श्रियै नमः वाणी हिरण्यगर्भाभ्या नमः उमामहेश्वराभ्या नमः लक्ष्मीनारायणाभ्या नमः इंद्रादष्टदिक्पालकदेवताभ्यां नमो नमः नानाविधपरिमलपत्रपुष्पाणि समर्पयामि धूपम् आग्रापयामि ओम धूरसिदोर्वदोर्वन्तं धूर्वतं योऽस्मान् धूर्वति तन्दोर्वयं वयं धूर्वामस्त्वं देवानामासि धूपमाग्रापयामि दीपं दर्शयामि धूपदीपानन्तरम् आचमनीयं समर्पयामि भूर्भुवस्सुवः पुरतस्थापितकदलीफलं सेव्यफलं नैवेद्यं निवेदयामि मध्ये मध्ये अमृतपानीं समर्पयामि हस्तं प्रक्षालयामि पादं प्रक्षालयामि मुखं प्रक्षालयामि कण्डूषणमाचमनं समर्पयामि पूगीफलसमायुक्तं नागवल्लीदलैरुतं कर्पूरचूर्णसंयुक्तं ताम्बूलं प्रतिगृह्यतां सुवर्णपुष्पदक्षिण ताम्बूलं समर्पयामि नमः सूर्याय चन्द्राय मंगलाय बुधाय च गुरुशुक्रशनिभ्यश्च राहवे केतवे नमः आदित्यादिवग्रदेवताभ्यो नमो नमः आद्यदीपं दर्शयामि devotees please repeat नमः सूर्याय चन्द्राय मंगलाय बुधाय च गुरुशुक्र शनिभ्यश्च राहवे केतवे नमः आदित्यादि नवग्रह देवताभ्यो नमो नमः प्रार्थनां समर्पयामि ओम मदा पूर्व संकल्पित रीत्या
ओम मद अस्त्या कलशे ओम सपरिवार समेताय लक्ष्मी समेत समादेव्या समेत वीर वेंकट सत्यनारायण स्वामिन् प्रार्थनं करिष्ये यागमण्डप मध्ये गोमेनो निलिप्य तत्र धान्यभारेण पीठं परिकल्प्य तदुपरि सौवर्णं राजितं ताम्रं वा करगं सुगन्धोदकपूरितं रत्न आटककूर्च स्रग्वस्त्रपल्लवसंहितं चन्दनाद्यपलिप्तं नारीकेलशिरस्कं विन्यस्य ओम इमं मे वर्णा शुद्धि अवामद्या जमटया त्वामवत्सराजके तत्त्वायामि ब्रह्मणा वन्दमानस्तदाचा आस्ते यजमानो अभिर्भिः अहेडमानो वर्णे अबोधिरिषकं समान आयुप्रमोषी अस्मिन् कलशे वरुणान्तर्गतपुण्डरीकाक्ष श्रीमन्नारायणाय नमः अस्मिन् कलशे आवाहयामि स्थापयामि पूजयामि ओम अस्य कलशे ओम श्री रमादेव्या समेत श्री सत्यनारायण स्वामिने नमः ओम शांताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगनिध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं ध्याये सत्यं गुणातीतं गुणत्रयसमन्वितं लोकनाथं त्रिलोकेशं कौस्तुभाभरणं हरिं नीलवर्णं पीतवासं श्रीवत्सवटिभूषितं गोविन्दं गोकुलानन्दं ब्रह्माद्भैरपि पूजितं सपरिवार समेताय रमादेव्या समेत वीरवेंकट सत्यनारायण स्वामिने नमः अस्मिन् कलशे ओम भूः आवाहयामि ओम भुवः आवाहयामि ओगं सुवः आवाहयामि भूर्भुवस्सुवः आवाहयामि स्थापयामि पूजयामि ओम अस्य श्री सत्यनारायण स्वामी देवता प्राणप्रतिष्ठापन महामन्त्रस्य ब्रह्मा विष्णुमहेश्वरशयः ऋग्यजस्सामथर्वाणि चन्नाहुंसि प्राणशक्तिपरा देवता ह्रां बीजं ह्रीं शक्तिः ह्रूं कीलकं श्री सत्यनारायण स्वामी देवता प्राणप्रतिष्ठा सिद्ध्यर्थे जपे विनियोगः ह्रां अंगुष्ठाभ्या नमः ह्रीं तर्जनीभ्या नमः ह्रूं मध्यमाभ्या नमः ह्रैं अनामिकाभ्या नमः ह्रौं कनिष्ठकाभ्या नमः ह्रहृदरकरपृष्ठाभ्या नमः ह्रां हृदयाय नमः ह्रीं शिरसे स्वाहा ह्रूं शिखायै वौषधे ह्रैं कवचाय हुं सहस्राय पट ऊर्भुवस्वरोपिति दिग्बन्धः ध्यानं रक्ताम्बोधिस्तपोतोलसरणसरोजादिरूढा कराब्जैः पाशं कोदण्डमिक्षुद्भवमसगनमप्यं कुशं पञ्चबाणान् बिभ्राणान् सृक्कपालं त्रिनेन विलसत्पीनवक्षोरुहाढ्या देवी बालार्कवर्णा भवतु सुखकरी प्राणशक्तिपराना ओम सपरिवार समेताय सत्यनारायण स्वामिने नमः ओम ह्रां ह्रीं क्रूं क्रों यारालावशस अंसः सो अंसः सत्यनारायण स्वामी प्राण मम प्राणः सत्यनारायण स्वामी जीवः मम जीवः वाग्मनश्चक्षुश्रोत्रजिह्वाग्राणैश्वासरूपेण बहिरागत्य अस्मिन् कलशे सुखेन सुखं चिरं तिष्ठन्तु स्वाहा ओम स्वामिन् सर्वजगन्नाथा यावत् पूजावसानकं तावत् त्वं प्रीतिभावेन बिम्बेऽस्मिन् कुम्भेऽस्मिन् चित्रेऽस्मिन् सन्निधिं कुरु सपरिवार समेताय सत्यनारायण स्वामिने नमः अत्र आवाहितो भव स्थापितो भव सन्नीतो भव सन्निरुद्धो भव अवकुण्ठितो भव सुप्रसन्नो भव वरदो भव शान्तो भव सुप्रसन्नो भव सर्वसिद्धिप्रदो भव श्री सत्यनारायण स्वामी देवताभ्यो नमः प्राणप्रतिष्ठापन सुमुहूर्तो अस्तु सुमुहूर्तो सुप्रतिष्ठितमस्तु अथ द्वारपालक पूजां करिष्ये पूर्वद्वारे द्वारश्री नमः चण्डा जयाय नमः विजयाय नमः दक्षिणद्वारे द्वारश्री नमः नन्दाय नमः सुनन्दाय नमः पश्चिमद्वारे द्वारश्री नमः बलाय नमः प्रबलाय नमः उत्तरद्वारे द्वारश्री नमः कुमुदाय कुमुदाक्षाय नमः तन्मध्ये नवरत्नखचित दिव्यसिंहासनस्योपरि सत्यनारायण स्वामिने नमः द्वारपालक पूजां समर्पयामि ओम आधारशक्ति नमः कूर्माय नमः क्षीरोदधये नमः ओम आग्नेयकोणे सिंहाय नमः कूर्माय नमः ज्ञानाय नमः वैराग्याय नमः ऐश्वर्याय नमः ओम अधर्माय नमः ओम अज्ञानाय नमः ओम वैराग्याय नमः ओम अनैश्वर्याय नमः ओम नमो भगवते विष्णवे सर्वभूतात्मने सुयोगपद्मपीठात्मने पीठाय नमः पीठादिदेवताभ्यां नमो नमः एतां गन्धपुष्पधूपदीपैः चित्रोपचारैः समर्पयामि
दिक्पालकपूजां करिष्ये इंद्राय नमः अग्नये नमः यमाय नमः निरृतये नमः ओम वरुणाय नमः वायवे नमः कुबेराय नमः ईशानाय नमः अष्टदिक्पालकदेवताभ्यां नमो नमः दिक्पालकपूजां समर्पयामि ओम कुसुमाक्षदां गृहीत्वा नानारत्नै समायुक्तं स्वर्णतेजो विभूषितम् आसनं देवदेवेश प्रीत्यर्थं प्रतिगृह्यतां श्रीरमादेव्या समेत वीरवेङ्कटसत्यनारायण स्वामिने नमः रत्नसिंहासनं समर्पयामि नारायण नमस्ते नरकार्णवतारक ग्रहाणवाद्यं सत्येश मम सौख्यं विवर्धय श्रीरमादेव्या समेत वीरवेङ्कटसत्यनारायण स्वामिने नमो नमः पादारविन्दयोः पाद्यं पाद्यं समर्पयामि व्यक्ताव्यक्तस्वरूपाय ऋषिकापतये नमः मया निवेदितो भक्त्याः अर्घ्योऽहं प्रतिगृह्यताम् श्रीरमादेव्या समेत सत्यनारायण स्वामिने नमः अर्घ्यं समर्पयामि मन्दाकिन्या स्वेद्वारी सर्वपाप अरं शुभं तदिदं कल्पितं देव्या सम्यक् आचम्यतां प्रभो श्री सत्यनारायण स्वामिने नमः आचमनीयम् आचमनीयम् आचमनं समर्पयामि तदिक्षीरकृतोपेदं शर्करा मधुसंयुतं मधुपर्कं ग्रहाणेदं सच्चिदानन्दविग्रह रमादेव्या समेत वीरवेङ्कटसत्यनारायण स्वामिने नमः मधुपर्कं निवेदयामि ओम आपोयिष्ठामयो भवस्तानमूर्जे दधातना महेरनाय चक्षसे यो वशिवतमोरसत्तस्य भाजयते नः उशतीरिव मातरः तस्मादरङ्गमावभोयच्चक्यया यजिन्वता आपो जनयथा च नः शुद्धोदकस्थानं समर्पयामि स्थानाङ्गं शुद्धाचमनीयं समर्पयामि वेदसूक्तसमायुक्ता यज्ञसामसमन्विता सर्ववर्णवितो देवा वाससी प्रतिगृह्यतां रमादेव्या समेत सत्यनारायण स्वामिने नमः वस्त्रार्थं साक्षात् नूतनवस्त्रं धारयामि वस्त्रार्थमक्षरान् समर्पयामि ब्रह्मा विष्णुमहेशेन निर्मितं ब्रह्मसूत्रकं यज्ञोपवीतदानेन प्रीतां कमलापतिः रमादेव्या समेत वीरवेङ्कटसत्यनारायण स्वामिने नमः यज्ञोपवीतं धारयामि यज्ञोपवीतार्थमक्षरान् समर्पयामि श्रीकण्ठचन्दनं दिव्यं गन्धाढ्यं समनोहरं विलेपनं सुरश्रेष्ठा चन्दनं प्रतिगृह्यतां श्रीरमादेव्या समेत सत्यनारायण स्वामिने नमः दिव्य श्रीचन्दनं धारयामि चन्दनस्योपरि हरिद्रा कुङ्कुमचूर्णम् ऊर्ध्ववर्णतिलकां धारयामि शालेयान् अक्षतान् श्वेतान् चन्द्राभान् विमलान् शुभान् ग्रहाण सत्यदेवेश पुराणपुरुषोत्तम श्रीरमादेव्या समेत सत्यनारायण स्वामिने नमः आभरणार्थम् अक्षरान् समर्पयामि ओम सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणे नमोस्तुते रमादेव्या समेत वीरवेङ्कटसत्यनारायण स्वामिने नमः कुङ्कुमचूर्णं धारयामि ओम माल्यानि च सुगन्धीनि मालित्यादिनि च प्रभो मया ऋतानि पूजार्थं पुष्पाणि प्रतिगृह्यतां श्रीरमादेव्या समेत वीरवेङ्कटसत्यनारायण स्वामिने नमः पुष्पमालिकान् समर्पयामि अतः सत्यनारायण स्वामी देवता परिपूर्ण अनुग्रह प्रसाद सिद्ध्यर्थम अंग पूजा पुष्प पूजा अष्टोत्तर शतनामावली अर्चन पूजां च करिष्ये ओम प्रथमतः अंग पूजां करिष्ये ओम सत्यदेवाय नमः पादौ पूजयामि सत्यात्मने नमः गुल्पो पूजयामि सत्यनिधये नमः जाननी पूजयामि सत्यसंकल्पाय नमः झंखे पूजयामि सत्याधीशाय नमः वोरुन् पूजयामि सत्यरूपाय नमः गुह्यं पूजयामि सत्यसेव्याय नमः जघनं पूजयामि सत्यवटवे नमः कटिं पूजयामि सत्योदराय नमः उदरं पूजयामि सत्यधर्माय नमः हृदयं पूजयामि सत्यकामाय नमः पार्श्वौ पूजयामि सत्येष्टाय नमः पृष्ठदेहं पूजयामि सत्यपरायणाय नमः स्कन्दौ पूजयामि सत्यशौर्याय नमः बाहून् पूजयामि सत्यभक्षाय नमः स्तौ पूजयामि सत्यं नमः कण्ठं पूजयामि सत्यवेद्याय नमः वदनं पूजयामि सत्याच्युताय नमः नासिकां पूजयामि सत्यधर्माय नमः श्रोत्रे पूजयामि सत्यपूर्णाय नमः नेत्रे पूजयामि सत्यौषधाय नमः भ्रुवौ पूजयामि सत्यानन्दाय नमः भ्रूमध्यं पूजयामि सत्यवपुषे नमः ललाटं पूजयामि सत्यग्रहरूपिणे नमः शिरः पूजयामि श्री सत्यनारायण स्वामिने नमः सर्वाणि अङ्गानि पूजयामि अतः पुष्पपूजां करिष्ये सत्यदेवाय नमः चम्पकपुष्पं समर्पयामि सत्यात्मने नमः जाजीपुष्पं समर्पयामि सत्यनिधये नमः कल्लारपुष्पं समर्पयामि सत्यसंकल्पाय शतपत्रपुष्पं समर्पयामि सत्याधीशाय नमः कमलपुष्पं समर्पयामि सत्यरूपाय नमः सेवन्तिकापुष्पं समर्पयामि सत्यसेव्याय नमः मल्लिकापुष्पं समर्पयामि सत्यवर्माय नमः सेवन्तिकापुष्पं समर्पयामि सत्यधर्माय नमः पादवीपुष्पं समर्पयामि सत्यधीराय नमः
गिरिकन्निका पुष्पं समर्पयामि सत्यकामाय नमः तुलसी पुष्पं समर्पयामि सत्यपरायणाय नमः पुन्नागपुष्पं समर्पयामि सत्यशौर्याय नमः कुन्दपुष्पं समर्पयामि सत्यक्षयाय नमः मालती पुष्पं समर्पयामि सत्यसंतुष्टाय नमः केतकी पुष्पं समर्पयामि सत्यरक्षाय नमः मन्दार पुष्पं समर्पयामि सत्याच्युताय नमः पाटली पुष्पं समर्पयामि सत्यधर्माय नमः अशोकपुष्पं समर्पयामि सत्यपूर्णाय नमः ताडिमी पुष्पं समर्पयामि सत्यानन्दाय नमः देवदार पुष्पं समर्पयामि सत्य उपशे नमः सुगन्धराज पुष्पं समर्पयामि सत्यग्रारोपिणे नमः अर्कपुष्पं समर्पयामि सत्यनारायण स्वामिने नमः पुष्पपूजां समर्पयामि सत्यनारायण स्वामिने नमः नानाविध पत्राणि समर्पयामि अतः अष्टोत्तरशतनामावलिर्चन पूजां करिष्ये ओम सत्यदेवाय नमः ओम सत्यात्मने नमः ओम सत्यभूताय नमः ओम सत्यपुरुषाय नमः ओम सत्यनाथाय नमः ओम सत्यसाक्षिणे नमः ओम सत्ययोगाय नमः ओम सत्यज्ञानाय नमः ओम सत्यज्ञानप्रियाय नमः ओम सत्यनिधये नमः ओम सत्यसंभवाय नमः ओम सत्यप्रभवे नमः ओम सत्यैश्वर्याय नमः ओम सत्यकर्मणे नमः ओम सत्यपवित्राय नमः ओम सत्यमंगलाय नमः ओम सत्यगर्भाय नमः ओम सत्यप्रजापतये नमः ओम सत्यविक्रमाय नमः सत्यसिद्धिदाय नमः ओम सत्याच्युताय नमः ओम सत्यवीराय नमः ओम सत्यबोधाय नमः ओम सत्यधर्माय नमः ओम सत्याग्रजाय नमः ओम सत्यसंतुष्टाय नमः ओम सत्यवराहाय नमः ओम सत्यपरायणाय नमः ओम सत्यपूर्णाय नमः ओम सत्यौषधाय नमः ओम सत्यशाश्वताय नमः ओम सत्यप्रवर्धनाय नमः ओम सत्यविभवे नमः ओम सत्यज्येष्ठाय नमः ओम सत्यश्रेष्ठाय नमः ओम सत्यविक्रमिणे नमः ओम सत्यधन्विने नमः ओम सत्यमेधाय नमः ओम सत्याधीशाय नमः ओम सत्यकृतवे नमः सत्यकालाय नमः ओम सत्यवत्सलाय नमः ओम सत्यवसवे नमः ओम सत्यमोघाय नमः ओम सत्यरुद्राय नमः ओम सत्यब्रह्मणे नमः सत्यामृताय नमः सत्यवेदांगाय नमः ओम सत्यचतुरात्मने नमः ओम सत्यलोके नमः सत्यशुचये नमः ओम सत्यार्चिताय नमः ओम सत्येन्द्राय नमः सत्यशंकराय नमः सत्यस्वर्गाय नमः ओम सत्यनियमाय नमः सत्यवेद्याय वेदाय नमः सत्यवेद्याय नमः ओम सत्यपीयूषाय नमः ओम सत्यमायाय नमः ओम सत्यमहिमाय नमः ओम सत्यसुरानन्दाय नमः सत्यसागराय नमः ओम सत्यतपसे नमः सत्यसिंहासनाय नमः सत्यमृगाय नमः ओम सत्यलोकपालकाय नमः सत्यस्थिताय नमः सत्यौषधाय नमः ओम सत्यदिक्पालकाय नमः सत्यधनुर्धराय नमः सत्याम्बुजाय नमः सत्यवाक्याय नमः ओम सत्यगुरवे नमः ओम सत्यन्यायाय नमः सत्यसाक्षिणे नमः सत्यसम्प्रदाय नमः ओम सत्यसम्प्रदाय नमः ओम सत्यवन्नये नमः सत्यवाजवे नमः ओम सत्यशेखराय नमः ओम सत्यानन्दाय नमः ओम सत्याधिराजाय नमः ओम सत्यश्रीपादाय नमः ओम सत्यगुह्याय नमः सत्योदराय नमः सत्यहृदयाय नमः ओम सत्यकमलाय नमः ओम सत्यनारायण नमः ओम सत्यहस्ताय नमः ओम सत्यबाहवे नमः ओम सत्यमुखाय नमः ओम सत्यदंष्ट्राय नमः ओम सत्यनासिकाय नमः ओम सत्यश्रोत्राय नमः ओम सत्यचक्षुषे नमः ओम सत्यशिरसे नमः सत्यमकुटाय नमः ओम सत्याभरणाय नमः ओम सत्यायुधाय नमः ओम सत्यश्रीवल्लभाय नमः ओम सत्यगुप्ताय नमः ओम सत्यपुष्कराय नमः ओम सत्यदृढाय नमः ओम सत्यभामा हृदाय नमः ओम सत्यग्रहरूपिणे नमः ओम सत्यनारायण देवताभ्यो नमः ओम सत्यप्रारणायुधाय नमो नमः ओम अष्टोत्तरशतनामावलिर्चन पूजां समर्पयामि ओम धूरसिदोर्वदोर्वन्तं धूर्वतं योऽस्मान् धूर्वदितं दोर्वयं वयं धूर्वामत्वं देवानामासीदुपमाग्रापयामि ओम मूर्धानं दिवोर्दिं पृथिव्या वैश्वानरमृताय जातमग्निं कविगं सम्राजमतिसिञ्जनानामासन्नाभात्रं तनयं तदेवा धूपमाग्रापयामि बुद्धिप्यस्वजातवेदो भग्धन्निरतिं मम पशोगुष्टमह्यमावह जीवनं च दिजोरिजा प्रत्यक्षदीपं दर्शयामि धूपदीपानन्तरम् आचमनीयं समर्पयामि भूर्भुवस्वः सुरभिमुद्राः प्रदर्श्य एव सविदः प्रसोवा ॐ ऋतपक्व अविश्यान्नं पायसाञ्च सशर्करा नानाविधं च नैवेद्यम् ये स्वामिं प्रतिगृह्यतां सर्वपापहरं रूपं नानाफलसमन्वितं मया ऋतानि पक्वानि प्रीत्यर्थं प्रतिगृह्यतां श्रीरमादेव्या समेत सत्यनारायणस्वामिने नमः सबादमहावक्षं निवेदयामि निवेदनान्तरं मध्ये मध्ये अमृतपानीं समर्पयामि
हस्तं प्रक्षालयामि, पादं प्रक्षालयामि, मुखं प्रक्षालयामि, गण्डूशनमाचमनं समर्पयामि। मुगीफलसमायुक्तं नागवल्लीदलैर्युतं कर्पूरचूर्णसंयुक्तं ताम्बूलं प्रतिगृह्यताम्। ताम्बूलचर्वणं समर्पयामि। ओम नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विद्युः प्रचोदयात्। उपचारदीपं दर्शयामि। योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति। चन्द्रमा वा पां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति। एवं वेद योपामायतनं वेद आयतनवान् भवति। राजाधिराजाय प्रसह्य साजिने नमो वयं वै ईश्वरवनाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वर वै ईश्वरवनो ददातु। कुबेराय वैश्रवणाय महाराजाय नमः। ॐ तद्ब्रह्म ॐ तद्वायु ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्प्रोर्नवः। अन्तच्चरति भूतेषु गुहायां विश्वमूर्तिषु त्वय्यज्ञत्वं वषट्कारत्वमिन्द्रत्वकं रुद्रत्वं विष्णुत्वं ब्रह्मत्वं प्रजापतिः तन्तदाप आपो ज्योतिरसो अमृतं ब्रह्मभूर्भुवस्सुवरोम्। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। सपरिवार समेताय वीरवेंकट सत्यनारायण स्वामिने नमः। वेदोक्तमन्त्रपुष्पाञ्जलिं समर्पयामि। यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि विनश्यन्ति प्रदक्षिण पदे पदे। प्रकृष्टपापनाशाय प्रकृष्टबलसिद्धये प्रदक्षिणं करोमि त्वा प्रसीद पुरुषोत्तम। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभावेन रक्षमां जनार्दन। अनन्तकोटिप्रदक्षिणनमस्कारान् समर्पयामि। छत्रचामराजमस्तोपचारान् समर्पयामि। चतुर्वेदप्रियस्वामिन् चतुर्वेदमवतारय। ॐ अग्निमीरे पुरोहितं यज्ञस्यादेव मृत्युजं होतारमृतदातामं। हरिः ओं हरिः ओं विषेत्वोर्जे त्वा वाजवस्तो वाजवस्थदेवो वत्सविता प्रार्पयदुष्टेष्टमाज कर्मणे। हरिः ओं हरिः ओं अग्न आयाज वीतजे गृणानो अव्यदातजे दिवोता सच्चिबर्हिषि। हरिः ओं हरिः ओं शन्नो देवी रविट्टय आपो भवन्तु वीतये शम्यो रवित्रवन्तरः। हरिः ओं हरिः ओं शन्नो मित्रशं वर्णः शन्नो भवत्पर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः। नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्माभवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम्। ॐ शान्ति शान्ति शान्तिः। आद्यं पुरुषमीचारं पुरभूतं पुरस्कृतं हृदमेकाक्षरं ब्रह्मा व्यक्ताव्यक्तकं सनातनं। स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महीमहीषाः। ओ ब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ता सुखिनो भवन्तु। सर्वं श्री सत्यनारायण स्वामी देवता पादार्पणमस्तु। तद्विष्णो परमं पदकं सदा पृच्छन्ति सूरयाः दिवि वचक्षुरातातं तद्विप्रासो विपन्यभोजाग्रवागं सत्समिन्दते विष्णोर्यत्परमं पदम्। जय बोलो सत्यनारायण भगवान की जय। ओम अष्टाक्षर मूल मंत्र जपम करिष्ये। ओम नमो नारायणाय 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 ओम नमो नारायणाय।
It's now time to hear the Satyanarayana Katha. We will begin with chapter 1. Once upon a time, the great Shaunak Muni and 88,000 other rishis assembled in the forest called Naimisharanya. Maharishi Suta, who was well versed in narrating the Puranas, was also present at that time. Shaunak Muni asked Maharishi Suta, O Maharishi, please tell us about the way by which mankind can attain moksha. Maharishi Suta answered, even the great sage Narada asked Lord Mahavishnu the very same question. Listen very carefully as I am going to tell you what Lord Vishnu himself told to the Narada Muni. During his travels to the various worlds, sage Narada came to visit the earth. There he saw people suffering in their lives due to their past karmas. Narada Muni was moved by witnessing such suffering and thought of Lord Narayana, who is ever so kind and full of love for his devotees. So sage Narada traveled to Vaikuntha, the abode of Lord Narayana. There he saw the beautiful sight of Lord Vishnu adorned with his conch, discus, mace, and lotus in his four hands, and with a garland around his neck. Narada spoke humbly, O Supreme Lord, the Savior of the destitute and the troubled, I surrender at thy feet. Lord Mahavishnu asked, Dear Narada, why you have come here? Tell me what is troubling you and what you want, and I will fulfill all your wishes. Narada replied, O Bhagavan, people on the earth are suffering in many ways as a result of their own past sinful deeds. Please bestow thy grace and tell me how they can be helped and how to end their suffering. Lord Narayana now spoke to Narada as follows. Narada, because of your kindness and your wish to help mankind, you have asked me these questions, and because of my kinship with you, I give you all the answers. Mankind can be rid of all its suffering by observing the Satyanarayana Vrata. This Vrata, when performed according to religious rites, will bring happiness, peace of mind, and prosperity in this life and moksha beyond. On hearing these words, Narada was filled with joy and said, O Lord, in your finite grace, please tell me the details involved in observing this vrata and the fruits and positive effects of such observances. Lord Narayana replied, On a full moon day, one must gather one's friends and relatives and perform the puja in the evening with devotion and offer to the Lord the fruits, ghee, milk, curd, butter, wheat flour, sugar, and honey to the Lord. After the puja is finished, the story of Lord Satyanarayana must be read to one and all present for the puja. After reading the story, prasada must be distributed to one and all. If the puja is thus performed, it will bring fulfillment of one's wishes, particularly in this Kali Yuga. This will bring contentment to the devotees observing the puja. With this, we end the first chapter of Satyanarayana Katha in the Revakanta of Skanda Purana. Bolo Sri Satyanarayana Bhagavan ki jai. नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् बोलो श्री सत्यनारायण भगवान की जय. Now let us hear the second chapter. Maharishi Suta continued his narration. O learned rishis, let me tell you the stories about the devotees who performed this puja in the past and achieved greatness. Once there lived a poor Brahmin in the city of Kashi. Plagued by his hunger, he used to wander around every day. Lord Vishnu, who is all kindness, appeared before the poor Brahmin in the form of an old man and asked, Why are you wandering around aimlessly? The poor Brahmin replied, Sir, I am very poor Brahmin, unable to bear the pangs of hunger. I wander around begging for alms. If you know a way to help me out of my misery, pray, tell me please. Whereupon Lord Mahavishnu, who was in the guise of an old man, said, O Brahmin, Lord Satyanarayana bestows his grace on his devotees and remove all their sorrows. So you should also observe this vrata and reap its benefit. Lord Vishnu then explained the details of the puja to the poor Brahmin and disappeared. The poor Brahmin immediately resolved to perform the Satyanarayana puja. After a sleepless night, he got up early in the morning and went to beg for alms. His mind was fixed only on the puja. That day, he got a lot of money with which he bought the necessary materials prescribed to him earlier by the Lord himself and
With that, he performed the puja with his friends and relatives. With the grace of Lord Satyanarayana, he was able to come out of his poverty and led a contented life. He continued performing this puja every month and finally attained the moksha. The assembled rishis who were listening to the Maharishi then asked, "O great one, please tell us in detail who else performed this puja." Maharishi Suta then continued his narration. One day, when the poor Brahmin of Kashi who was performing the puja, a woodcutter entered his house and asked for water. Seeing the puja being performed, the woodcutter inquired about the puja and its purpose. The Brahmin from Kashi, who is now more prosperous due to the Lord Satyanarayana's grace, he spoke as follows. This is called the Satyanarayana Pooja. Anyone who performs this puja will get riches. I myself have been bestowed with wealth. The woodcutter was delighted to hear about this puja. He learned the proper way to perform the puja and took the prasad and went on his way. With Lord Satyanarayana in his thought, he also resolved in his mind that he will perform the puja with whatever money he made that day. He went to the area in the city where rich people lived and sold all the wood for a good profit. With that money, he bought ghee, sugar, honey, butter, curd, milk, flour, fruits, and every other material and performed the puja properly and with devotion along with his friends and relatives. By the Lord Satyanarayana's grace, he too acquired enormous wealth and lived comfortably and attained moksha. With this, we end chapter 2 of Satyanarayana Katha in the Revakanta of Skanda Purana. Bholo Sri Satyanarayana Bhagavani ki jai. Narayanaya Vitmahe Vasudevaya Dhimahi. Tanno Vishnu Prachodayate. Bholo Sri Satyanarayana Bhagavani ki jai. Now let us hear the third chapter. Maharishi Suta continued. O best of ascetics, I will tell you yet another story. Long time ago, there lived a wise king called Alkamuka. He had mastered all his senses and always spoke the truth. He went to the temple every day and gave gifts to the learned people. His lotus-faced wife was a pure and pious woman. One day, the royal couple was performing the Satyanarayana Puja on the banks of river Bhadrashila. At that time, a merchant called Sadhu sailed by on a boat full of merchandise. Seeing the king performing the puja, Sadhu stopped the boat, got off, and addressed the king humbly. O king, would you kindly tell me what you are doing with such devotion and concentration? The king replied to him by saying, O Sadhu, I have no children. In order that I may be blessed with children, I am worshipping the Almighty Lord Satyanarayana. On hearing this, Sadhu said to the king softly and with respect, O king, kindly let me know how to perform this puja. I would also like to observe this vrita as I too have no children. The king proceeded to give Sadhu the merchant all the details about performing the puja. Sadhu with this returned home happily and told his wife about his encounter with the king and informed her that he has resolved to perform Satyanarayana Puja after a child is born. With the divine grace, Sadhu's wife Leelavati conceived a child, and in due course, a beautiful daughter was born to Sadhu and his wife. They named their daughter as Kalavati. Sadhu did not perform the puja after the daughter's birth, and Leelavati was dutifully reminding him about his promise to perform the puja. Sadhu said that he will perform the puja once his daughter Kalavati got married. Sadhu then put the whole matter out of his mind, carried on with his work and his daily life. In the meantime, Kalavati grew up and blossomed into a lovely girl. Sadhu sent out word to find a suitable groom for his daughter. One of his messengers found a young and handsome boy from a Vaishya family from Kanchananagar. Sadhu found the boy to be a suitable match for his beautiful daughter Kalavati. He celebrated his daughter's wedding with a great pomp and show. But unfortunately, Sadhu completely forgot about his promise to perform the Satyanarayana Puja, for which he was soon to learn a big lesson about the importance of keeping serious promises, especially ones that are related to the kind and all-knowing Lord Satyanarayana. One day, Sadhu set out on a business trip with his son-in-law. He stopped to trade in the city of Ratnapura, which was ruled by King Chandraketu. Then the event started to unfold as per the will of Lord Satyanarayana. Some thieves robbed King Chandraketu's treasury and were running away. The king's soldiers gave them hot pursuit.
The frightened thieves threw all the things they had stolen from the palace in Sadhu and his son-in-law's boat. The king's soldier found the stolen goods in Sadhu's and his son-in-law's boat, and hence arrested them and brought them before the king. Lord Satyanarayana's Maya was in full force by now. Without proper questioning, the king ordered that Sadhu and his son-in-law be chained and thrown into prison. Again, because of the Maya of the Lord, no one paid any attention to what Sadhu had to say in his own defense. Whereas King Chandraketu's soldiers had also confiscated all the merchandise of Sadhu and his son-in-law from their boat. Meanwhile, some robbers broke into Sadhu's house at his native place and stole all the valuables. Sadhu's family hence lost every possession. One day, due to extreme hunger, Kalavati left the house and wandered around looking for food. She arrived at a house where Satyanarayana Pooja was being performed. When the puja was finished, she gladly accepted and took the prasad, which was handed over to her. Leelavati asked her daughter where she had been, and Kalavati narrated her experience about the Satyanarayana Puja in some Brahmin's house. Leelavati remembered her husband's promise about performing the puja. Hence, she herself resolved to observe the vrata. She assembled all her relatives and friends and performed the puja and prayed that he forgives all the sins committed by her family. The magnanimous Lord was pleased with Leelavati's prayer. He appeared in the King Chandraketu's dream and ordered him to release Sadhu and his son-in-law as they were really innocent. Lord Satyanarayana also warned the king that he must follow the orders, else he will face terrible consequences and risk of even losing his kingdom and the whole family. The next morning, King Chandraketu informed his counselor about his dream and ordered that the two merchants be freed. Sadhu and his son-in-law stood before the king in fright, whereas the king asked for their forgiveness for his mistake and gave them large gift and also returned their merchandise in his soldiers as confiscated from their boat. The king then bade farewell to Sadhu and his son-in-law. With this, the third chapter of Lord Satyanarayana Katha is ended in the Reva Kanta of Skanda Purana. Bolo Šri Satyanarayana Bhagavan ki jai. Narayanaya Vitmahe Vasudevaya Dhimahi. Tanno Vishnu Prachodayate. Bolo Šri Satyanarayana Bhagavan ki jai. Now let us hear chapter 4. Sadhu and his son-in-law loaded their boat with riches given to them by the king and sailed homeward. Sadhu's earnestness with respect to devotion to the Lord in the past was still questionable, and therefore it is still subject to testing by the Lord if he so decide. Lord Satyanarayana appeared before Sadhu in the form of an ascetic and asked him what he was carrying in his boat. Without realizing that the ascetic was indeed Lord Satyanarayana himself, Sadhu was mockingly telling, "You ascetic, were you thinking of stealing my things from my boat? We do not have any valuables in the boat anyway. All we have are some leaves and creepers." So the ascetic told Sadhu, "So be it," and departed in great haste and stood by the shore. When Sadhu went back to the boat, he discovered to his horror that the boat was filled with leaves and creepers, and he had falsely told the ascetic. Sadhu fainted upon seeing this sight, but he was revived by his son-in-law, who thoughtfully said, "This must be the curse of the ascetic. He must be a mystic. Let us go and ask for our forgiveness." The two merchants went to the seashore where the ascetic was meditating. They fell at his feet and repeatedly begged for their forgiveness. Pleased by Sadhu's action, the kind and magnanimous Lord Satyanarayana said, "Sadhu, do not weep. You suffered because you broke your promises again and again." On hearing this, Sadhu again prayed to Lord Satyanarayana, saying, "O Lord, even Brahma and other devas cannot comprehend your form completely. How can I, with my limited knowledge, comprehend your various forms? I pray to you according to my limited knowledge. Please show me your true form and bless me." Upon hearing his prayer, the Lord was pleased and granted his wishes and restored Sadhu's merchandise on the boat and disappeared. The two merchants then joyfully sailed homeward. On reaching their hometown, they sent a messenger to their respective wives so as to inform them about their safe arrival. At that time, Leelavati and Kalavati were in the middle of performing Satyanarayana Puja.
Leelavati finished the puja properly and asked Kalavati to do so as well. Leelavati then hurried to the shore to meet her husband. In her eagerness, Kalavati rushed through the puja and ran to meet her husband without even taking the prasad. This action of Kalavati was clearly an indicator of her lack of sincerity in her puja, which to her was a lower priority when compared to meeting her husband. Kalavati learned her lesson quickly. Without any reason, due to the Lord's Maya, Kalavati saw the boat had been capsized and her husband drowned. Kalavati started weeping with a great sorrow at the turn of events. Sadhu was at a loss to know what to do, but still wanted to help his daughter Kalavati. Hence, he announced that he will perform the Satyanarayana Pooja and pray to Lord Satyanarayana again and again. At this juncture, Lord Satyanarayana, who is the savior of the sinners, was very pleased, and his voice was heard to say, "O Sadhu, your daughter did not took prasad and thus did not finish the puja properly in her haste to see her husband. Let her go home, have the prasad, and return." With full faith in the Lord, Kalavati, who was remorseful by this time, rushed home, took the prasad, and with great devotion. When she returned to the seashore, she found her husband back in the boat. Then Sadhu returned home happily with his wife, daughter, and son-in-law. Since then, Sadhu never failed to perform the Satyanarayana Puja every full moon day without fail. With the Lord's grace, he enjoyed all comforts in this world and finally attained moksha. With this, we end the fourth chapter of Satyanarayana Katha in the Revakanta of Skanda Purana. Bholo Sri Satyanarayana Bhagavan ki jai. Narayanaya Vitmahe Vasudevaya Dhimahi. Tanno Vishnu Prachodayat. Bholo Sri Satyanarayana Bhagavan ki jai. Now let us hear the last chapter 5. Maharishi Suta continued. Once there was a king called Tungadvaja who underwent a lot of misery after refusing the prasadam from the Satyanarayana Puja. One day after hunting, he was sitting under a shady tree. Some cowards were performing the Satyanarayana Puja nearby. The king, in his vanity, refused the prasad they offered. When he reached his palace, he found to his surprise that his kingdom, his 100 sons, his wealth, and everything were got destroyed. Then it occurred to him maybe that Lord Satyanarayana was probably displeased with him. So he went back to the cowards, prostrated himself before Lord Satyanarayana's altar, and performed the puja with great devotion. Lord Satyanarayana showed his blessing, and the king regained everything which he lost earlier. He lived happily and reached Vaikunta after his demise. Maharishi Suta said, "O holy man, I have narrated to you the Satyanarayana Katha, which was originally told by Lord Vishnu to sage Narada. By observing this vrata, mankind can attain moksha. In this Kali Yuga, observance of vrata can lead to gratification of one's wishes." Maharishi Suta concluded his narration by telling the assembled rishis what kind of blessings were given by the Lord to the people in these above stories. The poor Brahmin of Kashi was reborn as Sudama, the friend of Lord Krishna, who was blessed by Lord Krishna with prosperity and salvation. The woodcutter was reborn as Guha, who devotedly served Lord Rama and attained salvation. King Alkamukha was reborn as Dasratha, the father of Lord Rama himself. Sadhu was reborn as King Mayuradhwaja, who won the test Lord Krishna administered to him by offering his body to be cut into two halves and offered for charity. King Tungadvaja was reborn as Manu, the writer of laws, who gave to mankind the code of conduct for righteousness. With this, we end the last chapter, the fifth chapter, and narration of Maharishi Suta, after which Shaunak and other rishis returned to their respective places. Bolo Sri Satyanarayana Bhagavan ki jai. Narayanaya Vitmahe Vasudevaya Dhimahi. Tanno Vishnu Prachodayat. Bolo Sri Satyanarayana Bhagavan ki jai. Devotees, please repeat. Namaste Satya Devesha. Namaste Karunakara. Namaste Satya Vagisha. Namaste Satya Suprabho. Satyanarayanam Devam Vandeham Kamadam Vibhum Leelaya Vitatam Vishwam Ena Tasmai
नमो नमः श्री रमादेवी समेत श्री सत्यनारायण स्वामिने नमः। प्रार्थनां समर्पयामि। ॐ चरणं पवित्रं विदधं पुराणं येन पूतस्तरति दुष्कृतानि येन पवित्रेण शुद्धेन पूताः हरिपाप्मानमरादिन्तरेम। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। जय बोलो सत्यनारायण भगवान की